ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। श्रौत्रार्हन्ति च निर्गुण्यैर्महर्षिभिर्हृदिवं तोष्टुय्यमानोऽप्यगुणो विभुर्विजयते तराम्। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र स्वरप्रकरणं पठन्तः स्मः। स्वरप्रकरणेपि तिङन्तस्वरप्रकरणम् अस्माभिः पठ्यमानं वर्तते। अस्य प्रकरणस्य अस्माकं क्रमे चतुर्थः पाठः गतपाठः प्रवृत्तः। अस्मिन् चतुर्थे पाठे तत्र सर्वादौ तावत् विगतपाठे आरब्धस्य एहि मन्ये प्रहासे लृट् इत्येतस्य सूत्रस्य प्रत्युदाहरणविचारः कृतः। विशिष्टाः च केचन सिद्धान्ताः तत्र पठिताः। तत्र उक्तं प्रहासे किम् एहि मन्यसे ओदनं भोक्ष्ये इति सुष्ठु मन्यसे। नाम अत्र प्रहासः गम्यमानः नास्ति, अतः तत्र निषेधः न प्रवर्तते। नाम तिङः इति प्रवर्तते एव इति भावः। ततः गत्यर्थलोटा इत्यनेनैव सिद्धे नियमार्थः अयमारम्भः। एहि मन्ये युक्ते प्रहासे एव नान्यत्र एहि मन्यसे ओदनं भोक्ष्ये इति पठितं। तदनन्तरं सूत्रं पठितं जात्वपूर्वम् इति। अविद्यमानपूर्वं यज्जातु तियेन युक्तं तिङन्तं नानुदात्तं। सम्यक्। जातु भोक्ष्यसे इति उदाहरणं दृष्ट्वा ततः अपूर्वं किं कटं जातु करिष्यसि इति तत्र अस्माभिः दृष्टं। ततः अग्रे किं वृत्तं च चिदुत्तरम् इति सूत्रं पठितम्। अविद्यमानपूर्वं चिदुत्तरं यत्किं वृत्तं तेन युक्तं तिङन्तं नानुदात्तम् इति सूत्रस्य अर्थः दृष्टः। ततः विभक्त्यन्तं डतरडतमान्तं किमो रूपं किं वृत्तम् इति तत्र उक्तं। कश्चित् भुङ्क्ते इति, कतरश्चित् इति अपरं, कतमश्चिद्वा इति च अन्यत् उदाहरणमत्र दृष्टम्। उदाहरणत्रयं क्रमशः दृष्टम्। ततः तत्र पृष्टं चिदुत्तरं किं, को भुङ्क्ते अपूर्वमित्येव, रामः किञ्चित् पठति इति प्रत्युदाहरणविचारः अपि अस्माभिः कृतः। तदनन्तरम् अस्माभिः सूत्रं पठितम् आहो उताहो चानन्तरम् इति। आहो उताहो इत्याभ्यां युक्तं तिङन्तं नानुदात्तम् इति अर्थः अत्र दृष्टः। आहो उताहो वा भुङ्क्ते, तदनन्तरम् अनन्तरमित्येव, शेषे विभाषां वक्ष्यति, अपूर्वेति किं देव आहो भुङ्क्ते इत्यत्र विचारः कृतः। ततः शेषे विभाषा इति अग्रिमं सूत्रं पठितम्। आभ्यां युक्तं व्यवहितं तिङन्तं वा अनुदात्तम् इति सूत्रस्य अर्थः दृष्टः। एवं खलु आहो देवः पचति इति उदाहरणं तत्र साधितं। तदनन्तरं सूत्रं पठितं गत्यर्थलोटा लृण्ण चेत् कारकं सर्वान्यत्। अस्य अर्थः दृष्टः। गत्यार्थानां लोटायुक्तं तिङन्तं नानुदात्तं, यत्रैव कारके लोटु तत्रैव लृडपि चेत्। एवं खलु। ततः आगच्छ देवदत्त ग्रामं द्रक्ष्यस्येनम्, उह्यन्तां देवदत्तस्य शालयो रामेण भोक्ष्यन्ते इति उदाहरणद्वयं दृष्ट्वा ततः प्रत्युदाहरणविचारः कृतः। गत्यर्थे किं, पचदेव ओदनं भोक्ष्यसे अन्नं, लोटा किम्, आगच्छेर्देव ग्रामं द्रक्ष्यस्येनं, लृट् किम्, आगच्छदेव ग्रामं पश्यस्येनं, न चेदिति किम्, आगच्छदेव ग्रामं पिता ते ओदनं भोक्ष्यते। ततः सर्वं किम्, आगच्छदेव ग्रामं त्वञ्चाहञ्च द्रक्ष्याव एनमित्यत्रापि
निघातनिषेधो यथा स्यात् यल्लोडन्तस्य कारकं तच्चान्यच्च लृणन्तेनोच्यते इति तत्र अत्र उदाहरणानि प्रत्युदाहरणानि ससिद्धान्तं विचारितानि। तदनन्तरं सूत्रं पठितं लोट् च सूत्रस्य अर्थः दृष्टः। लोडन्तं गत्यर्थलोटायुक्तं नानुदात्तम् इति आगच्छदेव ग्रामं पश्य गत्यर्थेति किं नाम इति उदाहरणं दृष्ट्वा ततः प्रत्युदाहरणं दृष्टं गत्यर्थेति किं पचदैवौदनं भुङ्क्ष्वैनं लोट् किम् आगच्छदेव ग्रामं पश्यसि न चेत् कारकं सर्वाण्यदित्येव आगच्छदेव ग्रामं पश्यत्वेनं रामः सर्वग्रहणाद्विह स्यादेव आगच्छदेव ग्रामं त्वञ्चाहञ्च पश्यावः योगविभागः तु उत्तरार्थः इत्यपि विचारः कृतः इति एतावन्ति सूत्राणि अस्माभिः गते पाठे पठितानि। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। तत्र त्वञ्चाहञ्च द्रक्ष्यावयेनमिति अक्रियमाणे सर्वग्रहणं यत्र वाच्यं न भिद्यते तत्रैव भवितव्यम् इह न भिद्यते वाच्यम् एकत्रैकम् अन्यत्र द्वयमिति निघातप्रतिषेधो न स्यात् क्रियमाणे तु सर्वग्रहणे लोडवाच्यकारकापेक्षया लृडवाच्यकारकाधिक्ये अपि निघातप्रतिषेधः सिद्धः। लोट् च लृड्ग्रहणं विहाय गत्यर्थलोटा इति सम्पूर्णं सूत्रम् अनुवर्तते। तथा गत्यर्थेति आगच्छेति गत्यर्थलोटायुक्तं पश्येति तु निहितमेव अत्र पाठभेदेनापि समन्वयनं कृतम् अस्माभिः। तदनन्तरं योगविभाग उत्तरार्थ इति उत्तरो विकल्पो लोट् एव यथा स्यात् लृटो मा भूत् इति एतावत्पर्यन्तः च व्याख्याभागः अस्माभिः गते पाठे पठितः। अयम् अस्माकं क्रमे चतुर्थः पाठः तिङन्तस्वरप्रकरणस्यास्य प्रवृत्तः अभूत्। अधुना तावत् अस्मत्क्रमे तत्र पञ्चमः पाठः तिङन्तस्वरप्रकरणस्यास्य आरब्धो भवति। तत्र अग्रिमं सूत्रम् अधुना अस्माभिः पठनीयं वर्तते। मूले सूत्रं दृश्यते व्याख्याता तत्र इङ्गितं करोति विभाषितम् इत्युक्त्वा मूले सूत्रं दृश्यते विभाषितं सोपसर्गमनुत्तमम् इति। तत्र विभाषितम् इति प्रथमाविभक्तेः एकवचनान्तं पदं भवति। सोपसर्गम् इत्यपि प्रथमाविभक्तेः एकवचनान्तं भवति। अनुत्तमम् इत्यपि प्रथमाविभक्तेः एकवचनान्तमेव भवति। उपसर्गेण सह सोपसर्गम् अथवा उपसर्गेण सह वर्तते सोपसर्गम्। तत्र तेन सहेति तुल्ययोगे इति बहुव्रीहिः अत्र अवगन्तव्यः। न उत्तमम् अनुत्तमम् इति विग्रहे नैतत्पुरुषसमासः च अनुत्तमम् इत्यत्र अवगन्तव्यः। प्रकृते लोट् च इत्यतः लोट् इति अनुवर्तते। तद् व्याख्याता कथयन्नपि अस्ति पूर्वसूत्रम् अनुवर्तते नाम लोट् च इत्येतस्य अत्र अनुवर्तनम् अस्ति। ततः गत्यर्थलोटालिण्ण चेत् कारकं सर्वाण्यत् इति सूत्रं तिङतिङः इत्यतः तिङ् इति पदम् अपि च नलुट् इत्यतः न अनुदात्तं सर्वमपादादौ इति सूत्रं पदात् पदस्य इति च अधिकारद्वयम् अत्र अनुवर्तते। सम्यक्। ततः सूत्रस्य अर्थः द्रष्टव्यः। व्याख्याता किं कथयति प्राप्तविभाषा चेयं पूर्वेण कार्यमत्र प्राप्तं भवति सः तत् कार्यमत्र विकल्प्यते इति भावः। तत्र
मूले पश्यामश्चेत् सूत्रार्थः कृतः अस्ति लोडन्तं गत्यर्थलोटा युक्तं गत्यर्थेन विहितः यः लोट् तेन विहितं यल्लोडन्तं लोडन्तं गत्यर्थलोटा युक्तं तिङन्तं वानुदात्तं विकल्पेन अनुदात्ततां भजते इति भावः। सम्यक्। व्याख्याता कथयति गत्यर्थलोटायुक्तं लोडन्तं नाम व्याख्याता अपि सूत्रार्थं कथयन् अस्ति। गत्यर्थलोटायुक्तं लोडन्तं सोपसर्गम् उत्तमभिन्नं सम्यक् विभाषा नानुदात्तं स्यात् न चेत् कारकं सर्वान्यत् इति। नाम वस्तुतः अयम् अर्थः फलति। यद्यपि मूले यदुक्तं तिङन्तं वा अनुदात्तं विषयः तथैव, परन्तु यतः निषेधप्रकरणे खलु वयं स्मः अधुना, अतः निषेधस्य विकल्पः वस्तुतः वक्तव्यः। तत्रापि एकत्र प्रवृत्तिः निषेधस्य भवति, अपरत्र निषेधः न प्रवर्तते इति तु भवत्येव, एवं खलु। ततः उदाहरणं पश्यामः। आगच्छ देव ग्रामं प्रविश इति। सम्यक्। तर्हि पश्यन्तु, आगच्छ इति लोडन्तं वर्तते, गत्यर्थलोटायुक्तं वर्तते। ततश्च लोडन्तं गत्यर्थलोटायुक्तं तिङन्तं वा अनुदात्तं। तर्हि प्रकृते यत् प्रविश इति तिङन्तं वर्तते तस्य विकल्पेन तत्र विकल्पेन अनुदात्तता भवति इति भावः। नाम अत्र आगच्छ अपि च प्रविश इति अनयोः द्वयोः अपि क्रिययोः कर्तृकारकभूतः देवः समानः एव भवति। गम् धातुः आगच्छति, तत्र गत्यर्थकः अस्ति, तत्र लोटलकारोपि वर्तते। तादृशक्रियापदेन युक्तं प्रकृते वा यत् लोडन्तं क्रियापदं भवति प्रविश इति, तस्य तिङतिङः इत्यनेन सर्वानुदात्तता या प्राप्ता भवति सा प्रकृते विभाषितं सोपसर्गमनुत्तमम् इत्यनेन, अपि च सोपसर्गत्वमपि वर्तते, तत्र विकल्पेन निषेधः भवति। अतः इति उदात्तः भवति, ततः शेषनिघातः भवति, ततः स्वरितात् उदात्तादनुदात्तस्य स्वरितः इति स्वरितविधानं, ततः स्वरितात् संहितायाम् अनुदात्तानामिति प्रचयादिकं भवति। अपि च विकल्पेन इदं कार्यं भवति। पक्षे तु तत्र सर्वानुदात्तता भवत्येव इति भावः। प्रत्युदाहरणं विचार्यते। सोपसर्गं किम्? आगच्छ देवग्रामं पश्य। अत्र आगच्छेति अस्ति लोडन्तं वर्तते, परन्तु पश्य इति यद् अन्यत् अत्र लोडन्तं वर्तते, पश्य इति यत् अन्यत् क्रियापदं प्रकृते वर्तते, तत्र तदेव लोडन्तञ्च तद् वर्तते, तत्र उपसर्गः नास्ति इति कृत्वा प्रकृते उक्तः नियमः न भवति। व्याख्याता कथयति उपसर्गेण सह उपसर्गेण विद्यमान इत्यर्थः। सोपसर्गम् इति एतद्विषये उच्यमानम् अस्ति प्रत्युदाहरणविषये। सः शब्दः विद्यमानार्थः न तुल्ययोगे न हि उपसर्गस्य निघातप्रसङ्गः अस्ति। आगच्छदेव ग्रामं प्रविश, तत् सूत्रार्थविषये एव कथयन् अस्ति एषः। किं? सोपसर्गम् इति एवं खलु विभाषितमित्युक्त्वा तदनन्तरं सोपसर्गम् इति यद्यपि तत्र सूत्रार्थकरणे साक्षात् न उक्तं वर्तते, तदस्माभिः अवगन्तव्यम्। अतः सूत्रे सोपसर्गम् इति यदुक्तं तस्य इदं व्याख्यानं, किं व्याख्यात्रा यदुच्यमानं वर्तते, किम्? उपसर्गेण सह उपसर्गे विद्यमानः इत्यर्थः। सः शब्दः विद्यमानार्थः न तुल्ययोगे, न हि उपसर्गस्य निघातप्रसङ्गोऽस्ति, न उपसर्गस्य निघातप्रसङ्गः प्रकृते नास्ति इति सूत्रार्थसम्बद्धः एव अयं विचारः वर्तते। अग्रे कथयति आगच्छदेव ग्रामं प्रविश इति। इदम् उदाहरणं यदस्माभिः दृष्टं मूले। अत्र विषेति पक्षे निहितं फले शप्रत्ययस्य शप्रत्ययस्वरेण अन्तोदात्तं। यदा अन्तोदात्तं तदा तिङिचोदात्तवदिति गतेः निघातः भवति इति भावः। पश्य तदेव प्रत्युदाहरणं यदस्माभिः मूले आरब्धमासीत्। आगच्छदेव ग्रामं पश्य। अग्रे गच्छति प्रविशानीति उभयत्रापि पूर्वेण नित्यमेव निघातः।
अस्ति खलु अनुत्तमं किम् इत्युच्यते खलु। आगच्छदेव ग्रामं प्रविशानि अनुत्तममित्यपि उक्तं खलु। नाम उत्तमपुरुषभिन्नम् इति भावः। उदाहरणे अस्माभिः दृष्टं प्रविश इति उत्तमपुरुषस्य अस्ति वा नास्ति। अत्र तु उत्तमपुरुषस्य क्रियापदम् इदं भवति प्रविशानि, तत्तु नापेक्षितं, तत्र अयं विकल्पः न प्रवर्तते। एवं खलु उभयत्रापि पूर्वेण नित्यमेव निघातः इति भवति, नित्यतया एव निघातः अत्र भवति केन लोट् च इत्यनेन इति भावः। अन्यथा विकल्पः भवति स्म यदि अत्र अनुत्तमपुरुषः भवति स्म तदा। अग्रे कथयति प्रत्युदाहरणानि पूर्वसूत्रोक्तान्येव प्रशब्दपूर्वाणि योज्यानि। नाम लोट् च इत्यत्र यानि प्रत्युदाहरणानि उक्तानि सन्ति तान्येव अत्र वक्तव्यानि, परन्तु तत्र प्रशब्दपूर्वकत्वं भवतु इति, तदा तानि अत्र प्रत्युदाहरणानि सम्पद्यन्ते इति व्याख्यात्रा तत्र सारल्याय सूचना कृता। ततः अग्रिमं सूत्रम् अत्र पठ्यते। मूले व्याख्यायाञ्च सूत्रं दृश्यते, हन्त च इति। समीचीनम्। अत्र हन्त इति प्रथमं पदं यद्भवति तद् अव्ययभूतं भवति। च इति अव्ययपदं भवति। तत्र विभाषितं सोपसर्गमनुत्तमम् इत्यतः न एतत् समग्रमपि सूत्रम् अत्र अनुवर्तते। तत्र लोट् च इत्यतः लोट्, तिङ् इत्यतः तिङ्, न इति न लुट् इत्यतः अनुवर्तते। अनुदात्तं सर्वमपादादौ इति पदात् इति पदस्य इति च अधिकारः अत्र सम्पद्यते। सूत्रस्य अर्थः द्रष्टव्यः। व्याख्याता वदति पूर्वसूत्रमनुवर्तते लोटग्रहणञ्च तत्सर्वं समयुक्तमेव, तदाह हन्तेत्यनेनेत्यादीनि तत्र द्रष्टव्यं मूले। हन्त इत्यनेन युक्तं, तत्र सूत्रार्थः द्रष्टव्यः मूले। हन्त इत्यनेन युक्तम् अनुत्तमं लोडन्तं वानुदात्तं। सम्यक्, तावन्तीव निमित्तानि सन्ति। व्याख्याता कथयति प्राप्तविभाषेयं निपातेर्यद्यदि हन्तकुविन्ये चेच्चण् कच्चिद्यत्र युक्तमिति पठितं खलु। इति निघातनिषेधस्य सिद्धत्वात्, अतः एषा प्राप्तविभाषा वर्तते। सम्यक्, प्राप्तविभाषा अप्राप्तविभाषा उभयत्र विभाषा इति च अस्माभिः असकृतविचारितं वर्तते। हन्तप्रविशा इति। सम्यक्, अतः प्रकृते तिङ् इत्यनेन प्रविश इत्यत्र सर्वानुदात्तता नित्यं सर्वानुदात्तता या प्राप्ता तस्याः विकल्पेन निषेधः भवति। तर्हि प्रविश इति एकस्मिन् पक्षे सर्वानुदात्ततां भजते, अपरस्मिन् पक्षे न भजते, नाम विकल्पेन एषा व्यवस्था भवति इति भावः। ततः कथयति हन्त सोपसर्गमित्येव हन्तकुरु इत्यत्र न भवति इति भावः। अग्रे च तत्र उक्तं निपातेर्यद्यदि हन्त इति निघातप्रतिषेधः, हन्तकुरु इत्यत्र निघातस्य सर्वात्मना प्रतिषेधः एव भवति इति भावः। सम्यक्, नाम सर्वानुदात्तता न भवति, यथा यथं स्वरसञ्चारः भवति इति भावः। अनुत्तमं किं हन्त प्रभुञ्जावहै। प्रभुञ्जावहै इति लोडन्तमेव, प्र इति उपसर्गोऽपि तत्र वर्तते, परन्तु उत्तमपुरुषः वर्तते इति अस्ति क्लेशः। कथयति प्रभुञ्जावः इति नाम भुञ्जावहि इति कथयति व्याख्याता। भुजेर्लोट् भुजो नवने इत्यात्मनेपदञ्च हिः टेः एत्वं श्नम्। अत्रापि पाठः भ्रष्टः अस्ति, हिः नास्ति वहिः इत्यस्ति। पाठभेदं यदि पश्यामः तदा ज्ञायते। वहिः टेरेत्वं श्नम्
सम्यक्। आडुत्तमस्य पिच्च एत अयि अनुदात्तेत्वात् लसार्वधातुकम् अनुदात्तत्वं विकरणस्वरः भवति क्व प्रभुञ्जावहै इत्यत्र। सम्यक्। प्रकृतसूत्रस्य तु वृत्तिर्न भवति, यतः उत्तमपुरुषः वर्तते इति भावः। इति एतावान् विशेषः एतत् सूत्रगतः भवति। सम्यक्। ततः इदानीम् अग्रिमं सूत्रं पठामः। अग्रिमसूत्रं प्रति व्याख्याता इङ्गितं करोति आमः। सम्यक्। मूले सूत्रं पश्यामश्चेत् आम एकान्तरमामन्त्रितमनन्तिके इत्यस्ति। अस्य सूत्रस्य पदच्छेदमादौ पश्यामः। तत्र आमः इति पञ्चमी विभक्तेः एकवचनान्तं भवति। सम्यक्। ततः एकान्तरम् इति प्रथमाविभक्तेः एकवचनान्तं भवति। आमन्त्रितम् इत्यपि प्रथमाविभक्तेः एकवचनान्तं भवति। अनन्तिके इत्यपि इति सप्तमी विभक्तेः एकवचनान्तं भवति। सम्यक्। ततः तत्र विग्रहः द्रष्टव्यः। व्याख्याता विग्रहाय अनुसरणीयः। पश्यन्तु कथयति अन्तरयति इत्यन्तरं व्यवधायकम् एकम् अन्तरं यस्य तद् एकान्तरम्। एवं खलु बहुव्रीहिः वर्तते। एकान्तरशब्दस्य विग्रहः इत्थं ज्ञेयः। उदाहरणे निघाते प्रतिषिद्धे षाष्ठम् आद्युदात्तम्। एवं खलु षाष्ठम् आद्युदात्तं तद्विषये विचारयिष्यामः। आदौ सूत्रार्थं पश्यामः, ततः परम् उदाहरणं प्रति आगच्छामः। मूले तत्र सूत्रस्य अर्थः आदौ द्रष्टव्यः। किमुच्यते चेत् आमः परम् एकपदान्तरितम् आमः परम् एकपदान्तरितम् आमन्त्रितं नानुदात्तं। यद् एकपदान्तरितं यद् आमन्त्रितं वर्तते तद् अनुदात्तत्वं न भजते इति भावः। एवं खलु। नाम पादस्य आदौ यः आम् इति शब्दः भवति तस्मात् परतः एकस्य पदस्य व्यवधानेन युक्तम् आमन्त्रितसंज्ञकं यत् पदं वर्तते तस्य सर्वानुदात्तता भवति। विस्तरेण तदिदम् अस्माभिः उदाहरणेपि ज्ञास्यते। सम्यक्। आं पचसि देवदत्ता इति। एवं खलु उक्तं खलु आमः परम् एकपदान्तरितम् आमन्त्रितं नानुदात्तं। तर्हि संज्ञा अत्र वर्तते देवदत्ता इत्येतस्य। एकेन पदेन मध्ये व्यवधानं कृतं वर्तते आम् एतदनन्तरं तद् वर्तते पचसि इति। एवं खलु। अतः आमन्त्रितं नानुदात्तम्। आमन्त्रितसंज्ञकं यत् पदं वर्तते तस्य सर्वानुदात्तत्वस्य निषेधः भवति इति भावः। समीचीनम्। अत्र तिङन्तस्य सर्वानुदात्ततायाः निषेधस्य विषयः नास्ति। एवं खलु। आमन्त्रितसंज्ञकः यः वर्तते देवदत्ता इति तस्य सर्वानुदात्ततायाः निषेधस्य विषयः अत्र उच्यमानः वर्तते। सम्यक् इत्यस्ति। ततः तर्हि किं व्याख्याता किम् उदाहरणे निघाते प्रतिषिद्धे षाष्ठम् आद्युदात्तत्वं। नाम आष्टमिकं यद् वर्तते आमन्त्रितस्य च तेन सूत्रेण प्रकृते सर्वानुदात्तता प्राप्ता भवति। तस्याः सर्वानुदात्ततायाः प्रकृते निषेधः क्रियते। अतः आमन्त्रितस्य च इति यत् षाष्ठं वर्तते, षष्ठाध्यायस्थं यद् वर्तते सूत्रं तेन प्रकृते आद्युदात्तता भवति। ततः अनुदात्तं पदमेकवर्जम् ततः तदेव अनुदात्तं पदमेकवर्जम् इत्यनेन शेषनिघातः उदात्तादनुदात्तस्य स्वरितः इत्यनेन स्वरितविधानं स्वरितात् संहितायाम् अनुदात्तानाम् इत्यनेन तत्र प्रचयः च भवति इति भावः।
सम्यक्। ततः अग्रे प्रत्युदाहरणविचारः द्रष्टव्यः। किं कथयति? आमन्त्रितं किम् इति पृच्छति खलु। आं पचति देवदत्तः। आम् एतदनन्तरं पूर्णविरामस्य अपेक्षा नास्ति। आं पचति देवदत्तः। अत्र सर्वाणि निमित्तानि सन्ति, परन्तु देवदत्तः इति यद्वर्तते तस्य प्रकृते आमन्त्रितत्वं नास्ति इति। आमन्त्रितत्वं नास्ति इति कृत्वैव प्रकृते आम् एकान्तरमामन्त्रितमनन्तिके इत्यस्य प्रवृत्तिर्न भवति इति भावः। एवं खलु। अतः यथा यथं स्वरसञ्चारः अत्र पदेषु भवति। सम्यक्। तदनन्तरम् अनन्तिके किम्? आं पचसि देवदत्ता इति अग्रे पृच्छति। अनन्तिके किं नाम अतिनैकट्यं भवेत् इति। एवं खलु। तत्र देवदत्ता इति कथने तत्र प्लुतविधानं भवति खलु, अतः दूरता भवति। तादृशस्थले एव इदं प्रवर्तते। यत्र तु सामीप्यं वर्तते तत्र न इति भावः। अतः तत्र कथयति अत्र केचिद् अनन्तिकम्, अत्र केचन विचाराः उच्यमानाः सन्ति। आदौ सामान्यतया सरलतया यदि कथयामि तर्हि आं पचसि देवदत्ता इति। एवं खलु। तत्र आमन्त्रितत्वम् अस्ति देवदत्त इत्येतस्य, परन्तु दूरे विद्यमानस्य प्रकृते सम्बोधनविषयः अस्य आमन्त्रितस्य नास्ति। एवं खलु। अनन्तिकत्वं नास्ति, अन्तिकत्वमेव प्रकृते वर्तते। अन्तिकं समीपम्, अनन्तिकत्वं दूरम्। अतः प्रकृते सूत्रेण यदुक्तं तन्न भवति इति भावः। सम्यक्। अत्र कश्चन विचारः अस्ति, तद् पश्यामः। व्याख्याता किं कथयति एकवारं पठामः। प्रत्युदाहरणस्य सामान्येन तु स्पष्टीकरणं कृतमेव, अग्रे किं कथयन् अस्ति इति पश्यामः। कथयति अत्र केचिद् अनन्तिकम् अर्थात् दूरं तस्यैव सामर्थ्यात् एकश्रुतेर्निघातस्य च प्रतिषेधः। यदि निघातमात्रनिषेधोऽयं तदा निघातस्य एकश्रुत्या बाधितत्वात् इदं सूत्रं व्यर्थं स्यात् इति सामर्थ्यादेव च एतन्निषेधं प्रति एकश्रुतेः असिद्धत्वाभावः। प्लुतोदात्तस्तु न प्रतिषिध्यते इत्याहुः। अपरे तु अनन्तिक इत्यनेन यन्न दूरं न च सन्निकृष्टं तदुच्यते न दूरमेव, अन्यथा दूरमित्येव वदेत्। तेन अस्मिन्नेकश्रुतेः प्राप्तिरेव नास्ति, अदूरत्वात् प्लुतोदात्तोऽपि नोदाहर्तव्यः इति अत्र उभयथा यः विमर्शः भवति, यः विचारः भवति, सः विचारः अत्र उक्तः वर्तते अन्येषां विदुषां मतं पुरस्कृत्य इति एतत् सूत्रगतः विशेषः भवति। अग्रिमं सूत्रं प्रति इदानीं वयं गच्छामः। व्याख्याता अग्रिमसूत्रं प्रति इङ्गितं करोति यद्धितु। मूले सूत्रं पश्यामश्चेत् यद्धितु परं छन्दसि, यद्धितु परं छन्दसि इति। अत्र पदपरिचयः आदौ अस्माभिः प्राप्तव्यः। तत्र यद्धितु परम् इति प्रथमाविभक्तेः एकवचनान्तं पदं भवति। छन्दसि इति सप्तमी विभक्तेः एकवचनान्तं भवति। सम्यक्। तिङ् इत्यतः तिङ् इत्यनुवर्तते, नलुट् इत्यतः न इत्यनुवर्तते, अनुदात्तं सर्वमपादादौ इति पदात् इति पदस्य इति च अधिकारः अत्र सम्पद्यते। समीचीनं। ततः अस्य सूत्रस्य अर्थः द्रष्टव्यः। मूले कथयति तिङन्तं नानुदात्तं। तिङन्तम् इत्येतस्य विशेषणं भवति यद्धितु परं, यत् च हिश्च तुश्च। एवं खलु। यद्धितवः परे यस्मात् तद् यद्धितु परम्। एवं रीत्या अत्र बहुव्रीहिः अवगन्तव्यः। सम्यक्।
ततः उदाहरणं द्रष्टव्यम्। यद्धितुपरं यत् तिङन्तं तन्नानुदात्तं भवति इत्युक्तं खलु। उदसृजो यदङ्गिरः इत्यस्ति उदाहरणम्। उदसृजो यदङ्गिरः, तर्हि प्रकृते किं तिङन्तं पदं वर्तते तद्द्रष्टव्यम्। असृजः इति तिङन्तं पदं वर्तते, एवं खलु। तत्र तुदादिगणीयः सृजधातुः भवति, लङि सिपि अडागमादिकं कृत्वा इदं रूपं निष्पन्नं भवति इत्यस्ति। तर्हि किमुच्यते नाम ततः परं यत् इत्यपि अस्ति, अतः यद्धितुपरम् इदं वर्तते। अतः प्रकृते तिङतिङः इत्यनेन अस्य सर्वानुदात्तता तिङन्तस्य या प्राप्ता भवति तस्याः निषेधः यद्धितुपरं छन्दसि इत्यनेन सूत्रेण क्रियते इति भावः। सम्यक्। तर्हि सर्वानुदात्ततायाः यदि निषेधः जातः तर्हि अडागमः अत्र कृतः भवति, स च उदात्तः भवति। शिष्टस्वरं सतिशिष्टस्वरनियमं पुरस्कृत्य अनुदात्तं पदमेकं वर्जम् इत्यनेन अनुदात्तविधानं भवति। ततः स्वरितात् उदात्तादनुदात्तस्य स्वरितः इति स्वरितविधानं स्वरितात् संहितायाम् अनुदात्तानाम् इत्यनेन एकश्रुतिः च भवति। स च स्वरसञ्चारः अथवा स्वरनियमविशेषः आरम्भादेव अस्माभिः पठ्यमानः वर्तते। अतः तस्मिन् विचारे क्लेशो न स्यात् इति अहं चिन्तयामि। व्याख्याता कथयति तुजादेः सृजेर्लङि सिप्यट् इति। सम्यक्। अग्रे उशन्तिः इत्यस्ति। उशन्तिः इति उदाहरणान्तरं वर्तते। यतः यत् युक्तस्य यत् परस्य उदाहरणं दृष्टं, हि परस्य उदाहरणमिदम् उच्यमानं वर्तते। उशन्तिः व्याख्याता कथयति वशकान्तौ अदादिः क्व उशन्ति इत्यत्र लटि झोन्तः ग्रह्यादित्वात् सम्प्रसारणम् इति कथयति। सम्यक्। तर्हि प्रकृते अपि तदेव तिङतिङः इत्यनेन प्राप्तस्य सर्वानुदात्तत्वस्य यद्धितुपरं छन्दसि इत्यनेन निषेधः भवति। सम्यक्। वशधातुः उदात्तः, सम्यक्। अन्येषां प्रकृते अनुदात्तता भवति, ततः हि इत्यस्य इति उदात्तात् परतः तत्र अनुदात्तविधानं भवति। स्वरितादिकं च अत्र तत्र स्वरितादिविधानं द्रष्टव्यं भवति। स्वरितविधानम् अत्र प्रायः न भवति। यतः उशन्ति इति अस्ति खलु, वशधातुः तु उदात्तः भवति धातोः इत्यनेन, ततः शेषनिघातः भवति, एवं खलु। ततः अत्र हि इति यः वर्तते, प्रयुक्तः यः वर्तते, सः उदात्तः भवति। अतः उदात्तः यदा परतः भवति तदा उदात्तात् परतः अनुदात्तस्य स्वरितत्वं न भवति इति अत्र स्वरविवेकः द्रष्टव्यः, चिन्तनीयः। अस्तु। अग्रे यद् हि तु परस्य तिङन्तस्य उदाहरणं द्रष्टव्यं वर्तते। तत्र उच्यते आख्यास्यामि तु ते इत्यस्ति, एवं खलु। अत्र आख्यास्यामि इति तिङन्तं, ततः परतः तु अस्ति, अतः तु परम् इदं तिङन्तं वर्तते। सम्यक्। अतः प्रकृते तिङतिङः इत्यनेन प्राप्तं यत् सर्वानुदात्तत्वं तस्य यद्धितुपरं छन्दसि इत्यनेन निषेधः भवति। सम्यक्। तु इति शब्दः प्रकृते वर्तते, अतः तत्र अपि च स्य इति उदात्तभूतः भवति। ततः अनुदात्तं पदमेकवर्जम् इत्यनेन शेषनिघातः। ततश्च तास्यनुदात्तं विदुतोपदेशाल्लसारवधातुकमनुदात्तमह्निमगमोः इत्यनेन मि इत्यस्य अनुदात्तता भवति। तथा उदात्तादनुदात्तस्य स्वरितः इत्यनेन स्वरितविधानं च अत्र भवति। तद् निपातेर्यद्यद् इति
हि च तुपश्य इति च सिद्धे नियमार्थमिदम् एतैरेव परभूतैर्योगे नान्यैः इति नाम नियमः कश्चन अत्र उच्यमानः वर्तते। नाम निपातैर्यद्यदि हन्त इत्यनेनैव सिद्ध्यति अयं निषेधः, पुनः हि च इत्यनेनापि सिद्ध्यति। तुपश्य इति च सिद्धे एवं खलु, तुपश्य इत्यपि तत्र सूत्रम् इति च सिद्धे, तुपश्य पश्यताः इच्छन्दसि इति सूत्रं पूर्वं पठितं खलु, इति च सिद्धे नियमार्थं, नाम इदं सूत्रं नियमार्थं वर्तते। एतैः एव परभूतैः योगे नान्यैः इति भावः। तर्हि नान्यैः नाम कैः तत् कथयति, नान्यैः यद्यदि हन्त्येत्यादिभिः इत्यर्थः इत्युच्यते। एवं खलु। तर्हि अस्य प्रयोजनार्थम् अग्रे लक्ष्यं दर्शयति, नाम अस्य सिद्धान्तस्य नियमस्य कथनस्य कथयति। जाये स्वारोहावैः इति मूले पश्यन्तु, जाये स्वारोहावैः कथयति, जाये स्वारोहाव एहि तदेव कथयति मूले, एहि इति गत्यर्थलोटायुक्तस्य लोडन्तस्य निघातो भवति इति कथयति व्याख्याता। नाम क्रियापदं परिचाययति, रुहेर् लोट् वस् शप् आरोहाव इति क्रियापदविषये कथयति। शप् आडुत्तमस्य पिच्च लोटो लङ्वत् इति लङ्वतभावात् नित्यङ्गितः इति सलोपः। सम्यक्। आङ् पूर्वात् इणो लोट् एवं खलु। क्व इति एहि विषये उच्यते अधुना। सिपो हिः एहि तेन परभूतेन युक्तस्य रोहाव इत्यस्य लोट् च इति प्राप्तः निघातप्रतिषेधः नियमान् निवर्त्यते इति। एतेन नियमात् निवर्त्यते, तेन स्वशब्दाश्रयः निघातः बोध्यः। एवं खलु। स्वाशब्दे रोरि इति लोपः, क्व उदाहरणे स्वारोहाव एहि एवं तत्र पदच्छेदः वर्तते। ढ्रलोपस्य इति दीर्घः। स्वो रोहाव इति पाठे तु छान्दसत्वात् उत्वं, नाम यदि एवं पाठः दृश्यते तर्हि तु छान्दसत्वात् उत्वं वक्तव्यम् इति भावः। नाम तदेव लोट च इत्यनेन यः निघातः तस्य निघातस्य प्रकृते प्रतिषेधः एतन्नियमकारणात् तत्र निवर्त्यते, नाम सः निषेधः प्रकृते न भवति इति भावः। अर्थात् निघातरूपं सर्वानुदात्तत्वं प्रकृते भवत्येव इति एतेन सिद्धान्तेन अत्र अन्ततः ज्ञाप्यते। सम्यक्। इति सूत्रारम्भद्वारा एतावान् सिद्धान्तः अत्र ज्ञापितो भवति इति भावः। ततः अग्रिमं सूत्रम् अधुना वयं पठामः। व्याख्याता अग्रिमसूत्रं प्रति इङ्गितं करोति। चनचि एष्विति सूत्रमादौ वयं पठामः। चनचिदिव गोत्रादितद्धिताम्रेडितेष्वगतेः इति भवति अग्रिमं सूत्रम्। तत्र पदच्छेदः आदौ अस्माभिः द्रष्टव्यः। सूत्रे चनचिदिव गोत्रादितद्धिताम्रेडितेषु इति सप्तमीविभक्तेः बहुवचनान्तं पदं भवति। ततश्च अगतेः इति पञ्चमीविभक्तेः एकवचनान्तं पदं भवति पदच्छेदः। चनश्च चित्च इवश्च गोत्रादयश्च तद्धिताश्च आम्रेडितञ्च चनचिदिव गोत्रादितद्धिताम्रेडितानि तेषु चनचिदिव गोत्रादितद्धिताम्रेडितेषु तत्र गोत्रादिशब्देपि गोत्रादिः येषान्ते गोत्रादयः इत्थं विग्रहः ज्ञेयः। अग्रे अगतेः नगतिः अगतिः तस्मात् अगतेः इति विग्रहः ज्ञेयः।
एष्विति सूत्रार्थः किं किम् अनुवर्तते इत्यपि चिन्तनीयं खलु. तिङतिङः इत्यतः तिङ् इत्यनुवर्तते. नलुट् इत्यतः न इत्यनुवर्तते. अनुदात्तं सर्वमपादादौ इति पदात् इति पदस्य इति च अधिकारः अत्र सम्पद्यते. सम्यक्. तत्र सूत्रार्थः द्रष्टव्यः. येषु षट्सु कति सन्ति एते? षट् वर्तन्ते. परतः येषु षट्सु परतः तिङन्तं नानुदात्तं. तिङन्तं यद् भवति तद् अनुदात्ततां न भजते. व्याख्याता कथयति चन चित् इव गोत्रादि तद्धित आम्रेडित येष्वित्यर्थः. इहापि गोत्रादयः कुत्सनाभीक्ष्ण्ययोः एव गृह्यन्ते इति तिङो गोत्रादीत्यत्रैव उक्तं. नाम तिङो गोत्रादीनि इति सूत्रपठनसमये एव अयं विषयः पूर्वमेव स्फुटीकृतः वर्तते. अतः सः विषयः स्मर्तव्यः. प्रथममेव सूत्रमत्र पठितं खलु अस्माभिः. तिङो गोत्रादीनि कुत्सनाभीक्ष्ण्ययोः. अतः तत् स्मर्तव्यम्. समीचीनम्. अतः एकमेकम् उदाहरणं पश्यामः. प्रथमं सर्वादौकः अस्ति चन इति अस्ति. तत्सम्बद्धम् उदाहरणमस्ति देवः पचति चन इति. सम्यक्. तर्हि अत्रापि तदेव तिङतिङः इत्यनेन सर्वानुदात्तता प्राप्ता, परन्तु प्रकृतसूत्रेण चनचिदिव गोत्रादि तद्धितां व्रेडितेष्वगतेः इत्यनेन सूत्रेण सर्वानुदात्ततायाः निषेधः भवति. तस्मात् कारणात् धातुः उदात्तः वर्तते. धातोः इत्यनेन अतः अन्ये सर्वेपि अत्र अनुदात्तः भवन्ति. ततः उदात्तादनुदात्तस्य स्वरितः इत्यनेन स्वरितविधानं स्वरितात् संहितायाम् अनुदात्तानाम् इत्यनेन च प्रचयः अत्र जायते इति भावः. सम्यक्. ततः चित् इत्येतत् सम्बद्धम् उदाहरणं द्रष्टव्यं. देवः पचति चित् इत्यस्ति. अत्रापि तदेव तिङतिङः इत्यनेन सर्वानुदात्तता पचति इत्येतस्य प्राप्ता भवति, परन्तु चनचिदिव इत्यादि सूत्रमाध्यमेन सर्वानुदात्ततायाः निषेधः भवति. पूर्वोदाहरणवदेव प्रकृतेपि स्वरव्यवस्था अवगन्तव्या. पचति इत्यत्र चनचित् इव इव इत्येतत् सम्बद्धम् उदाहरणम् उच्यते देवः पचतीव. सम्यक्. अत्रापि तिङतिङः इत्यनेन तत्र चनचिदिव इत्यनेन निषेधः भवति. सम्यक्. इव इति परतः अस्ति एव. तदनन्तरं किमुक्तं गोत्रादि. गोत्रशब्दे परतः उदाहरणमुच्यते देवः पचति गोत्रं. सम्यक्. अत्रापि तिङतिङः इत्यनेन प्राप्ता या सर्वानुदात्तता तस्याः चनचिदिव गोत्रादि तद्धितां व्रेडितेष्वगतेः इत्यनेन निषेधः भवति. पचति इत्यत्र स्वरप्रक्रिया पूर्ववदेव अवगन्तव्या. ततः गोत्रादि एतदनन्तरं वर्तते तद्धितः. सम्यक्. तद्धितसम्बद्धम् उदाहरणमुच्यते देवः पचति कल्पं. व्याख्याता पचति कल्पम् इति कथयति तत्रानुदात्तः एव तद्धितो ग्राह्यः. अन्यत्र तद्धितस्वरेण तिङन्तस्वरः बाध्यते. अयं पचति देश्यः. अत्र तत्रानुदात्तता इत्युक्तं खलु. तत्र तस्थाने अ इति द्रष्टव्यं. बहुत्र अत्र अ इति दृश्यते. अत्रानुदात्तः एव तद्धितो ग्राह्यः इत्युच्यते. सम्यक्. अपि च अत्र अस्माभिः कल्पप्रत्ययविषये पठितं खलु तद्धितेषु. ईषदा समाप्तौ कल्पदेशीयरः इति तत् स्मर्तव्यं. कथयति अत्र अनुदात्तः एव तद्धितो ग्राह्यः इति कथयति. अन्यत्र तद्धितस्वरेण तिङ्स्वरः बाध्यते. अयं पचति देश्यः. नाम अन्यत्र क्व अन्यत्र नाम पचति देश्यः इत्यत्र इति व्याख्याता अत्र कञ्चन विचारं कथयन् अस्ति. तर्हि प्रकृते किं भवति? पचति इत्येतस्य सर्वानुदात्तता तिङतिङः इत्यनेन या प्राप्ता भवति तस्याः निषेधः चनचिदिव गोत्रादि तद्धित इत्यनेन निषेधः भवति इति भावः.
ततः पचति इत्यत्र स्वरप्रक्रिया पूर्ववदेव अवगन्तव्या भवति। समीचीनं। ततः अग्रिमं सूत्रं नैव अग्रिमम् उदाहरणं द्रष्टव्यं। किमुक्तम्? आमन्त्रितविषयः अस्ति खलु, क्षन्तव्यम्, आम्रेडितविषयः अस्ति खलु, तत्र उच्यते तस्य परमाम्रेडितम् इति च वयं जानीमः। देवः पचति पचति इत्यस्ति। अतः पचति पचति इत्यत्र द्वितीयः पचति यः वर्तते तस्य आम्रेडितसंज्ञा वर्तते। अतः तिङ्गतिङः इत्यनेन सर्वानुदात्तता या प्राप्ता तस्याः चनचिदेव गोत्रादितद्धिताम्रेडित इत्यादिसूत्रद्वारा निषेधः भवति। एवं खलु अगतेः इति पठितं। तत्र तत्तिङन्तं गतिसंज्ञकात् परतः न भवेत्। सर्वेषु उदाहरणेषु अपि अस्माभिः दृष्टं खलु, यादृशं तिङन्तम् अपेक्षितं तद् गतिसंज्ञकात् परतः नास्ति। परन्तु पृच्छति खलु मूले अगतेः किं देवः प्रपचति जनाः। अत्र प्र इति गतिसंज्ञकः यः वर्तते ततः परतः तिङन्तं वर्तते पचति इति। अतः तत्रायं निषेधः न प्रवर्तते इति भावः। सम्यक्। फलतः तिङतिङः इत्यनेन सर्वानुदात्तता एव प्रपचति इत्यत्र भवति, पचति इत्यत्र भवति इति भावः। सम्यक्। इति अयम् एषः विशेषः, एतावान् विशेषः अस्मिन् सूत्रे भवति। अधुना अग्रिमं सूत्रं वयम् अत्र पठामः। तत्र मूले व्याख्यायाञ्च अग्रे सूत्रं दृश्यते, चादिषु च इति। चादिषु इति सप्तमी विभक्तेः बहुवचनान्तं पदं भवति। च इति अव्ययपदं च भवति। सम्यक्। तत्र च आदिः येषान्ते चादयः, चादयो सत्त्वे इत्यत्र अस्माभिः पठिताः चादयः गणः अपि तत्र पठितः आसीत्, भवन्तः स्मरेयुः। एवं खलु, एवं विग्रहः ज्ञेयः। गतसूत्रात् चनचिदिव गोत्रादितद्धिताम्रिडेष्वगतेः इत्यतः अगतेः इति अनुवर्तते। सम्यक्। ततश्च तिङतिङः इत्यतः तिङ् इत्यनुवर्तते। ततश्च नलुट् इत्यतः न इत्यनुवर्तते। ततः अनुदात्तं सर्वमपादादौ इति पदात् इति पदस्य इति च एते अधिकाराः अत्र लभ्यन्ते। एवम् अनुवृत्तिविचारं कृत्वा ततः सूत्रस्य अर्थः द्रष्टव्यः। मूले सूत्रार्थः उच्यते, चवाः हैवेषु तिङन्तं नानुदात्तम्। यतः अत्र चादिगणे च वा ह अह एव इत्येते शब्दाः पठ्यन्ते खलु। अतः एतेषु परतः तिङन्तं नानुदात्तं। तिङन्तं यद् वर्तते तद् अत्र अनुदात्तं न भवति। व्याख्याता कथयति न च वाः हैवयुक्त इति सूत्रे निर्दिष्टाश्चादयः अत्र गृह्यन्ते सन्निकृष्टत्वात्, न तु चादयो सत्त्वे इति सूत्रनिर्दिष्टाः विप्रकृष्टत्वात्। नाम समीपे यत् सूत्रं वर्तते तत्र निर्दिष्टाः एव अत्र चादयः ग्राह्याः, न तु तत्र चादिषु इत्यत्र पठिताः चादयः अत्र ग्राह्याः। अतः मया यत् पूर्वमुक्तं चादिषु चादयः पठिताः तेषु अत्र केचन वर्तन्ते, परन्तु सर्वे न तत्र विद्यमानः सर्वे न इति अत्र अवधानं कर्तव्यं। तदेतदाह चवाः हैवेषु परेष्विति इति। सम्यक् इति अस्ति। तर्हि सूत्रस्य अर्थः स्पष्टः एव अस्ति। अतः उदाहरणानि पश्यामः। देवः पचति च खादति च कथयति। उभयत्र खादतीत्यस्य निघातप्रसङ्गः एव नास्ति, नानावाक्यत्वात् इति कथयति। नाम पचति इत्यस्यैव तत्र निघातप्रसङ्गः वर्तते। एवं खलु। अग्रे कथयति, चवा योगो हि समुच्चये विकल्पे वा सति भवति, स च अनेकस्य धर्मः इति कृत्वा उदाहृतम्।
एवं खलु तद् अग्रिमम् उदाहरणविषये उच्यमानं वर्तते वा इति द्रष्टव्यं। तर्हि देवः पचति च खादति च इत्यत्र तदेव तिङ् तिङः इत्यनेन सर्वानुदात्तता या प्राप्ता भवति तस्याः निषेधः चादिषु च इत्यनेन क्रियते। ततः पचति इत्यत्र स्वरप्रक्रिया यथा पूर्वम् अवगन्तव्या भवति। सम्यक्। ततश्च चवायोगे इत्येतस्मिन् विषये अग्रे वदिष्यति वा इति द्रष्टव्यम्। ततः पूर्वम् अगतेः इत्येव इत्युक्तं खलु, देवः प्रपचति च इति। अत्र तु गतेः परतः नाम प्र इति गतिसंज्ञकः यः वर्तते ततः अग्रे अत्र पचति वर्तते। अतः प्रकृते तत्र तिङ् इति सर्वानुदात्तता भवत्येव, तस्य निषेधः न प्रवर्तते इति भावः। सम्यक् इत्यस्ति। प्रपचति च इति तु अस्ति एव, प्रखादति च इत्यपि अस्ति एव खलु। प्रखादति च इत्यपि दृश्यते खलु, तद्विषये चर्चा अत्र अवगन्तव्या। तदनन्तरं किमुक्तं मूले, प्रथमस्य च वा योगे इति निघातः प्रतिषिध्यते, द्वितीयं तु निहन्यते एव। नाम प्रथमस्य कस्य, देवः प्रपचति इत्यत्र, एवं खलु इति निघातः प्रतिषिध्यते, द्वितीयं तु निहन्यते, द्वितीयस्य तु अत्र निघातः भवत्येव इति कथयति। चवायोगे प्रथमा इति च सूत्रम् अस्माभिः अग्रे पठनीयं वर्तते। अस्तु, व्याख्याता किं कथयति, चवायोगो हि समुच्चये विकल्पे वा सति भवति, स च अनेकस्य धर्मः इति कृत्वा उदाहृतं। तद् अग्रिमसूत्रस्य सूत्रं पठित्वा इतोपि अयं विषयः स्फुटतां यास्यति, व्याख्यातुः एषा पङ्क्तिः च इतोपि स्फुटतां यास्यति। समीचीनं। ततः अग्रिमं सूत्रम् अधुना अत्र पठामः। व्याख्याता अग्रिमसूत्रं प्रति इङ्गितं करोति, कथयति चवा। मूले पश्यामश्चेत् सूत्रं भवति चवायोगे प्रथमा इति। चवायोगे इति सप्तमी विभक्तेः एकवचनान्तं पदं भवति, प्रथमा इति प्रथमाविभक्तेः एकवचनान्तं भवति। सम्यक्। विग्रहः चश्च वाश्च चवौ, तयोः योगः अथवा ताभ्यां योगः चवायोगः, तस्मिन् चवायोगे। सम्यक्। तिङ् इत्यतः तिङ् इत्यनुवर्तते, नलुट् इत्यतः न इत्यनुवर्तते, अनुदात्तं सर्वमपादादौ इति, पदात् इति, पदस्य इति, एते च अधिकाराः अत्र लभ्यन्ते, अत्र सम्पद्यन्ते। सम्यक्। ततः सूत्रार्थाः मूले दृश्यते, चवेत्याभ्यां योगे प्रथमा तिङ् विभक्तिः नानुदात्ता इति। एवं खलु, तिङामपि विभक्तिसंज्ञा भवति खलु, विभक्तिश्च सुपः इति सर्वं पठितमस्ति खलु। अतः योगे प्रथमा तिङ् विभक्तिः या भवति सा अनुदात्तत्वं न प्राप्नोति। व्याख्याते प्रथमेति स्त्रीलिङ्गस्य निर्वाहमाह प्रथमा तिङ् विभक्तिः, प्रथमम् उच्चारिता तिङ् विभक्तिरित्यर्थः। अगतेः इति प्रथमसूत्रे च अनुकृष्टत्वात् इह नानुवर्तते, नाम अगतेः इति अत्र नानुवर्तते इति भावः। सम्यक्। उदाहरणं पश्यामः। गाश्चारयति वीणाञ्च वादयति इत्यस्ति। गाश्चारयति वीणाञ्च वादयति, अत्र च इत्यनेन योगः अस्ति। वीणां वा वादयति, एवं च अपि च वा इति अनयोः आभ्यां द्वाभ्यामपि अत्र योगः वर्तते। अतः तिङ् इत्यनेन प्रकृते क्रियापदयोः चारयति वादयति इत्यनयोः सर्वानुदात्तता प्राप्ता भवति, परन्तु चवायोगे प्रथमा इत्यनेन तस्याः सर्वानुदात्ततायाः निषेधः क्रियते। एवं खलु। ततः यथा इदमत्र स्वराः प्रवर्तन्ते इति किल। ततः अग्रिमम् उदाहरणमस्ति, इतो वा सातिमीमहे इति इत्यस्ति। प्रकृते इतो वा सातिमीमहे इति वेदे प्रयोगः
भवति। ईमहे इत्यत्र क्रियापदं भवति। वा इत्यनेनापि योगः कृतः वर्तते। अतः तिङ् इत्यनेन ईमहे इत्यत्र सर्वानुदात्तता या प्राप्ता तस्याः चवायोगे प्रथमा इत्यनेन निषेधः क्रियते इति भावः। मीमहे ईमहे इति सातिम् ईमहे इत्येव अत्र वक्तव्यं। सत्यम्, ईमहे इत्येव क्रियापदम्। अपि च वस्तुतः गते उदाहरणे एकः विषयः नोक्तः मया। किमुक्तं? प्रथमा तिङ्विभक्तिः नानुदात्ता। सम्यक्। प्रथमपुरुषः अत्र तथा न उक्तं, परन्तु प्रथमा तिङ्विभक्तिः नाम चारयति वादयति इत्यनयोः प्रथमं तिङन्तं यद् वर्तते चारयति तस्य अनुदात्तत्वं यद् भवति, सर्वानुदात्तत्वं यद् प्राप्तं भवति तस्य निषेधः भवति। अतः वादयति इत्यत्र सः निषेधः न। सम्यक्। एवमेव प्रकृते इतो वा सातिम् ईमहे इत्यत्र द्रष्टव्यम्। इदानीम् अत्र तु एकमेव पदं दृश्यते खलु, ईमहे इति। तर्हि तिङन्तद्वयं न दृश्यते। ततः प्राथमिकं तिङन्तम् अत्र कथं, प्राथमिकी तिङन्तविभक्तिः अत्र कथं ईमहे इति ग्राह्या इति चेत् तत्र कथ्यते उत्तरवाक्ययोः अनुषञ्जनीयतिङन्तापेक्षया इयं प्राथमिकी। तद्व्याख्याता कथ्यते। पश्यन्तु, नाम अत्र अत्र वेदे इतोपि उदाहरणान्तरेण अत्र वाक्यान्तरम् अत्र भवति इति भावः। तदेव कथ्यते। दिवो वा पार्थिवा दधि इन्द्रं महो वा रजसः इत्येतयोः इत्यर्थः उत्तरवाक्ययोः। एवं खलु? तर्हि प्रकृते तत्र नाम दिवो वा पार्थिवादादधि आदधि इति क्रियापदत्वेन तत्र द्रष्टव्यम्। अतः प्रकृते प्रथमं यद् वर्तते मीमहे इत्यत्र सर्वानुदात्तता, मीमहे इत्येतस्य सर्वानुदात्तता या प्राप्ता भवति तस्याः सर्वानुदात्ततायाः निषेधः क्रियते इति भावः। सम्यक्। अग्रे व्याख्याता किं कथयति इति पश्यामः। ननु श्रुतस्यैव तिङन्तस्य अत्र अनुषङ्गः तत् कथं प्राथम्यम् इति चेत् अनुषक्तस्य अपि औपाधिकं भेदं पुरस्कृत्य प्राथम्याश्रयणेन निघातनिषेधस्य छन्दसि बहुषु दृष्टत्वात्। नाम छन्दसि तथा प्रयोगाः दृश्यन्ते। अतः तत्र साक्षात् यदि नाम न श्रूयमाणं वर्तते अन्यत् क्रियापदं, तर्हि अनुषक्तस्य अत्र औपाधिकं भेदं पुरस्कृत्य ईमहे इत्यस्य प्राथमिकत्वं प्रतिपाद्यते। कुतः? वेदे तथा स्वरव्यवस्था कारणात्। एतच्च इहैव मन्त्रे नियमेन मुष्टिहत्यया इति च मन्त्रे वेदभाष्ये स्पष्टं। नाम वेदभाष्येपि एषः विचारः कृतः दृश्यते इति भावः। समीचीनम्। अग्रे कथयति योगे किं योगग्रहणं कृतं खलु, चवायोगे किं योगे योगग्रहणस्य अपेक्षा का इति चेत् कथयति पूर्वभूतयोः अपि योगे निघातार्थम्। नाम च अपि च वा इति परतः एव अपेक्षितम् इति नास्ति। एवं खलु? पूर्वमपि यदि एतौ क्रियापदात् भवतः तदा अपि तगाश्च चारयति वीणां वा वादयति पूर्वं स्तः एतौ तौ। अतः पूर्वं क्रियापदात् अथवा तिङन्तात् पूर्वं यदि एतौ स्तः तदापि निघातार्थं पूर्वभूतयोः अपि योगे निघातार्थम् इदं भवति इति उच्यते। अस्तु, निघातनिषेधार्थम् इति वक्तव्यं न वा? प्रथमाग्रहणं द्वितीयादेः तिङन्तस्य मा भूत्। प्रथमा इति ग्रहणेन द्वितीयादेः तिङन्तस्य यथा अयं निषेधः न प्रवर्तेत तदर्थं प्रथमाग्रहणम् अत्र कृतं वर्तते इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रं पुरस्कृत्य वयम् अग्रिमे पाठे उपस्थिताः भविष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। श्रौत्रार्हन्ती च नैर्गुण्यैर्महर्षिभिरहृदिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतराम्। एवञ्च तिङन्तस्वरप्रकरणस्यास्य अस्माकं क्रमे एष पञ्चमः पाठः सम्पन्नताङ्गतः। अग्रिमे पाठे अग्रिमं सूत्रमादाय पुनः उपस्थितः भविष्यामः। तावता नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।